भगवति हेशिति कण्ठकुटुम्बिनि भूरि कुटुम्बिनि भूरि कृते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते झण झण झिंझिमि जिंकृत
ते भवदे भगं वदवनं श्रीमन्तघण्टैरवं लक्ष्मीरसम्माय नमः पात्राणि समर्पयामि मातरं मे मदगैडवग्रैडप्राणावहारोद्यमे हेरानिर्मितधूम्रलोचनवदे हे चण्डभण्डार्थिनि विशेषे रक्तबीजनवदे रक्तेरणं भावये कुम्भत्वं सुरसंहराशोदं तुभ्ये नमस्ते नन्दिते शङ्कारि चापि शरमन्नकरान्द्रनेत्रां दिग्नेत्रां सुकलया विदग्निरेणां सम्मन्नितां सुदुर्दिग्गरकां प्रदुर्गां पूर्वायुवां देववर्गां नमामि दुर्वोपमां दृढयां चक्रजगलवन्विदां शूलवज्रयुक्तां ध्याये दुर्गामेकदां पूर्णेन्दुप्रदवज्जलं निगमनं सेनं तुदारात्तदां भक्तानां हृदयाकराभ्यवरमय दिव्याय दैवयुगदां देहि सौभाग्यमारोग्यं देहि धर्मं देहि सर्वकामान् देहि सुभद्रां च मनोन्कोषां सुक्षेत्रां सुकारिकां देहि देहि बलं ओम प्रदानं प्रदेवत्वं देवी विश्वादिहारिणी त्रैलोक्यवादिरामेण्डे लोकानां वरदाभवन् यानिकानि जपानि जन्मान्तरकृतानि च कानितानि विनश्यं देवदक्षिणं पदे पदे अहोऽहं भावकर्मा मम भावसम्भव दैवां कृपया देवा शरणागतवत्सल अन्यथा चक्रमे त्रयदानदा देवदं